ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Narayaniyam Dashakam 8 Shloka 4. 50 50 50 अब्दम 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 अधुना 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 पञ्चाशदब्दमधुना पञ्चाशदब्दमधुना पञ्चाशदब्दमधुना। स्ववयः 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 अर्धरूपम् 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 स्ववयोर्धरूपम् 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 पञ्चाशदब्दमधुना स्ववयोर्धरूपम् पञ्चाशदब्दमधुना स्ववयोर्धरूपम् पञ्चाशदब्दमधुना स्ववयोर्धरूपम्। एकं परार्धम् एकं परार्धम् एकं परार्धम् अतिवृत्य हि अतिवृत्य हि अतिवृत्य हि परार्धम् अतिवृत्य हि परार्धम् अतिवृत्य हि परार्धम् अतिवृत्य हि परार्धमतिवृत्य हि परार्धमतिवृत्य हि परार्धमतिवृत्य हि। वर्तते असौ वर्तते सौ वर्तते सौ। एकं परार्धमतिवृत्य हि एकं परार्धमतिवृत्य हि एकं परार्धमतिवृत्य हि वर्ततेऽसौ वर्ततेऽसौ वर्ततेऽसौ। एकं परार्धमतिवृत्य हि वर्ततेऽसौ एकं परार्धमतिवृत्य हि वर्ततेऽसौ एकं परार्धमतिवृत्य हि वर्ततेऽसौ। पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। पञ्चाशदब्दमधुना स्ववयोर्धिरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। तत्र अन्त्य तत्र अन्त्य तत्र अन्त्य तत्रान्त्य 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 रात्रिजनितान् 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 तत्रान्त्य रात्रिजनितान् तत्रान्त्य रात्रिजनितान् तत्रान्त्य रात्रिजनितान् कथयामि भूमन् कथयामि भूमन् कथयामि भूमन्। तत्रान्त्य रात्रिजनितान् तत्रान्त्य रात्रिजनितान् तत्रान्त्य रात्रिजनितान् कथयामि भूमन् कथयामि भूमन् कथयामि भूमन्। तत्रान्त्य रात्रिजनितान् कथयामि भूमन् तत्रान्त्य रात्रिजनितान् कथयामि भूमन् तत्रान्त्य रात्रिजनितान् कथयामि भूमन्। पश्चात् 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 दिन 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 पश्चाद्दिन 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 अवतरेण च अवतरेण च अवतरेण च पश्चाद्दिन अवतरेण च पश्चाद्दिन अवतरेण च पश्चाद्दिन अवतरेण च पश्चाद्दिनावतरणे च पश्चाद्दिनावतरणे च पश्चाद्दिनावतरणे च भवत् विलासान् भवत् विलासान् भवत् विलासान् पश्चाद्दिनावतरणे च भवत् विलासान् पश्चाद्दिनावतरणे च भवत् विलासान् पश्चाद्दिनावतरणे च भवत् विलासान्। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवत् विलासान्। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवत् विलासान्। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवत् विलासान्। पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्। पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्। पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्। पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्। पञ्चाशदब्दमधुना स्ववर्योर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्। पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्। पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्।